श्री शुक्राष्टोत्तरशतनामावणि ॐ शुक्राय नमः ॐ शुचिये नमः ॐ शुभगुणाय नमः ॐ शुभदाय नमः ॐ शुभलक्षणाय नमः ॐ शोभनाय नमः ॐ शुभ्ररूपाय नमः ॐ शुद्धस्फटिकभास्कराय नमः ॐ दीनार्तिहारकाय नमः ॐ दैत्यगुरवे नमः ॐ देवादिवन्दिताय नमः ॐ काव्यासक्ताय नमः ॐ कामपालाय नमः ॐ कवये नमः ॐ कल्याणदायकाय नमः ॐ भद्रमूर्तये नमः ॐ भद्रगुणाय नमः ॐ भार्गवाय नमः ॐ भक्तपालनाय नमः ॐ भोगदाय नमः ॐ भुवनाध्यक्षाय नमः ॐ भुक्तिमुक्तिफलदाय नमः चारुशीलाय नमः ॐ आरुरूपाय नमः ॐ चारुचन्द्रनिभाननाय नमः ॐ निधये नमः ॐ निखिलशास्त्रज्ञाय नमः ॐ नीतिविद्यादुरन्धराक्षाय नमः ॐ सर्वलक्षणसम्पन्नाय नमः ॐ सर्वापगुणवर्जिताय सर्वा नमः ॐ समानाधिकनिर्मुक्ताय नमः ॐ सकलागमपारगाय नमः ॐ भृगवे नमः ॐ भोगकराय नमः ॐ भूमिसुरपालनतत्पराय नमः ॐ मनस्विने नमः ॐ मानदाय नमः ॐ मान्याय नमः ॐ मायातीताय नमः ॐ महाशयाय नमः ॐ बलिप्रसन्नाय नमः ॐ अभयदाय नमः ॐ बलिने नमः ॐ बलपराक्रमाय नमः ॐ भवपाशपरित्यागाय नमः ॐ बलिबन्धविमोचकाय नमः ॐ घनाशयाय नमः ॐ गणाध्यक्षाय नमः ॐ कम्बुग्रीवाय नमः ॐ कलाधराय नमः ॐ कारुण्यरससम्पूर्णाय नमः ॐ कल्याणगुणवर्धनाय नमः ॐ श्वेताम्बराय नमः ॐ श्वेतवपुषे नमः ॐ चतुर्भुजसमन्विताय नमः ॐ अक्षमालाधराय नमः ॐ अचिन्त्याय नमः ॐ अक्षीणगुणभासुराय नमः ॐ नक्षत्रगणसञ्चाराय नमः ॐ नयदाय नमः ॐ नीतिमार्गदाय नमः ॐ वर्षप्रदाय नमः ॐ ऋषिकेशाय नमः ॐ क्लेशनाशकराय नमः ॐ कवये नमः ॐ चिन्तितार्थप्रदाय नमः ॐ शान्तमतये नमः ॐ चित्तसमाधिकृते नमः ॐ आदिव्याधिहराय नमः ॐ भूरिविक्रमाय नमः ॐ पुण्यदायकाय नमः ॐ पुराणपुरुषाय नमः ॐ पूज्याय नमः ॐ कुरुहूतादिसन्नुताय नमः ॐ अजेयाय नमः ॐ विजितारातये नमः ॐ विविधाभरणोज्ज्वलाय नमः ॐ कुन्दपुष्पप्रतिकाशाय नमः ॐ मन्दहासाय नमः ॐ महामतये नमः ॐ मुक्तफलसमानाभाय नमः ॐ मुक्तिदाय नमः ॐ मुनिसन्नुताय नमः ॐ रत्नसिंहासनारूढाय नमः ॐ रतस्थाय नमः ॐ रजतप्रभाय नमः ॐ सूर्यप्राग्देशसञ्चाराय नमः ॐ सुरशत्रुसुहृदे नमः ॐ कवये नमः ॐ तुलावृषभराशिय नमः ॐ दुर्धराय नमः ॐ धर्मपालकाय नमः ॐ भाग्यदाय नमः ॐ भव्यचारित्र्याय नमः ॐ भवपाशविमोचकाय नमः ॐ गौडदेशेश्वराय नमः ॐ गोप्त्रे नमः गुणिने नमः ॐ गुणविभूषणाय नमः ॐ ज्येष्ठानक्षत्रसम्भूताय नमः ॐ ज्येष्ठाय नमः ॐ शुचिस्मिताय नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः सन्तानफलदायकाय नमः ॐ सर्वैश्वर्यफलप्रदायकाय नमः ॐ सर्वगीर्वाणसन्नुताय नमः ॐ शुक्राय नमः इति श्रीशुक्र अष्टोत्तरशतनामावलिसम्पूर्णम्